राम राम हरे कृष्णा हरे कृष्णा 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 हरे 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 राम हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे हरे కొంచెం దగ్గరకు చాలు ఫస్ట్ ఇంకా దూరం పెట్టు మంచిగా కనబడతారు हरे कृष्णा कृष्ण कृष्ण हरे हरे చాలు చాలు బాగుంది మంచిగా మంచిగా కనబడాలి కదా हरे राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्णा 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 हरे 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 राम राम हरे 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 कृष्ण सच्चिदानंद विग्रह अनादिरादि गोविंद सर्वकारण कारणम चिंतामणि प्रकर पद्म सुगल्भ वृक्ष दक्षावृतेषु सुरवीर विकारयन्तम् लक्ष्मी सहस्रशत संभ्रम सेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि वेणुं प्रणन्तमरविन्ददलायताक्षं वरहावतं समसितं बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलशन्वनमाल्यवंशी रत्नागदं प्रणयकेलि कलाविलासम् श्यामं त्रिभङ्गललितं नियतप्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अन्धानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मयसदुज्ज्वलविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि पन्थासुकोटिशतवत्सरसम्प्रगम्य वायोरथाभिमनसो मुनिपुङ्गवानां
सोऽप्यस्ति यत्कवचसिंहविचिन्ततत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितं जगदण्डकोटिं यच्चक्षिरस्ति जगदण्डचयाय दन्तः अण्डाण्डरस्तपरमाणुचयान्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितधियो मनुजास्तथैव सम्प्राप्यरूपमहिमा समयानभूषा स्तुत्यैवमेव निगमं प्रतितैस्तवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मय सर्वप्रतिलाभिताभिः निजरूपतया कलाभिः गोलोकमेव निवसक्ष्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनच्चुरितभक्तिविलोचनेन सन्ताः सदैव हृदयेषु विलोकयन्ति यं श्यामसुन्दरमचिन्त्य गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिसुतराणि यमेन तिष्ठन् नानावतारमकरोद्भुवनेषु किन्तु कृष्णं स्वयं सबभवत्परमपुमान्यो गोविन्दमादिपुरुषं तमहं भजामि यस्या प्रभा प्रभवतो जगदण्डकोटि कोटिस्वशेषवसुधादिविभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदण्डशतानि सूते त्रैगुण्यतद्विषवेदविदायमाना सत्त्वावलम्बिपरसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयनतामनासु प्राणिनां प्रतिफलं परतामुपेत्या लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि जगाम्यतले च तस्य देवी महेशहरिदामसुतेषु तेषु ते प्रभावनिचयादिताश्चयेन गोविन्दमादिपुरुषं तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका सायैव यस्य भुवनानि विपत्तिदुर्गा इच्छानुरूपमपि यस्य रकेशवेशा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधिकालविशेषयोगा सञ्जायते न हि तथापि तवस्त्रिहेतो यं श्यामसुन्दरमचिन्त्य गोविन्दमादिपुरुषं तमहं भजामि दीपाचिरेणमीशामकरमोऽप्येत्या दीवायतेन ग्रहेषु समानकर्म यश्चाकृतेन हि विष्णुचया विभाति गोविन्दमादिपुरुषं तमहं भजामि याकाननालवजले भजति स्म योगा निद्रामनन्तजगदण्डसलोमकूपा आधारशक्तिमवलम्ब्य परां समूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिःश्वतकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथा विष्णुर्महाशयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वामिदाश्मकरलेषु निजेषु तेजा श्रियं यत्र कथयत्र वितत्र तत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विदाय कुम्भा वन्दे प्रणामसमये जगन्नाथराजाः विघ्नमहन्तुमनमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि
अग्निर्मही गगनमम्बुमरुन्ति चच्च कालस्मतास्तु मनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविनाशकलाग्रहाणां राजा समस्तसुरमूर्तिरचेषकेशा यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापनिचयासुतयस्य पांसि ब्रह्मादिकीटपटकावदयस्य जीवा यद्दत्समात्रप्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रगोपमतमेन्द्रमहोत्सकर्म मन्दानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिभाजां गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजप्रणयाति भीति वात्सल्यमोहगुरुगौरवसेव्यभावै संचिन्ततस्य सतचिन्तनमापुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रियकान्ता कान्ता परमपुरुषा कल्पतरगो द्रुमाभूमिश्चिन्तामणि घनमयेतोऽयममृतं कथागानं नाट्यं गमनमपि वंशीवियसखि चिदानन्दं ज्योति परमपि तदास्माकमपि च स यत्राशिरवेन्द्रियगच्छ सुमः निमेषादात्यो वा वदति नहि यच्चापि समयः भजे श्वेताद्वीपं नमाम्यगोलोकमिति यम् इदं तस्ते शान्ताकृतिर्गचालाकविपये ईश्वरा परमा कृष्णा सच्चिदानन्दविग्रह अनादिरादिर्गोविन्द सर्वकारणकारणम् हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे कृष्ण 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 हरे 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 राम राम